अथ 34 सर्गः। तस्यास्तद्वचनम् श्रुत्वा हनूमान् हरिपुङ्गवः दुःखाद्दुःखाभिभूताय सान्त्वमुत्तरमब्रवीत्। अहम् रामस्य सन्देशाद्देवि दूतस्तवागतः। वैदेहि कुशली रामः सत्त्वाम् कौशलमब्रवीत्। यो ब्राह्ममस्त्रम् वेदांश्च वेदविदाम्बरः सत्त्वाम् दाशरथी रामो देवि कौशलमब्रवीत्। लक्ष्मणश्च महातेजा भर्तुस्तेऽनुचरः प्रियः। कृतवान् शोकसन्तप्तः शिरसा तेऽभिवादनम्। सा तयोः कुशलम् देवी निशम्य नरसिंहयोः प्रतिसंहृष्ट सर्वाङ्गी हनूमन्तमथाब्रवीत्। कल्याणी बत गाथेयम् लौकिकी प्रतिभाति मा। एति जीवन्तमानन्दो नरम् वर्षशतादपि। तयोः समागमे तस्मिन् प्रीतिरुत्पादिताद्भुता। परस्परेण चालापम् विश्वस्तौ तौ प्रचक्रतुः। तस्यास्तद्वचनम् श्रुत्वा हनूमान् मारुतात्मजः सीतायाः शोकतप्तायाः समीपमुपचक्रमे। यथा यथा समीपम् स हनूमानुपसर्पति तथा तथा रावणम् सा तम् सीता परिशङ्कते। अहो धिक् कृतमिदम् कथितम् हि यदस्य मे। रूपान्तरमुपागम्य स एवायम् हि रावणः। तामशोकस्य शाखाम् तु विमुक्त्वा शोककर्षिता। तस्यामेवानवद्याङ्गी धरण्याम् समुपाविशत्। अवन्दतमहाबाहुस्ततस्ताम् जनकात्मजाम्। सा चैनम् भयसन्त्रस्ता भूयो नैनमुदैक्षता। तम् दृष्ट्वा वन्दमानम् च सीता शशिनिभानना। अब्रवीद्दीर्घमुच्छ्वस्य वानरम् मधुरस्वरा। मायाम् प्रविष्टो मायावी यदि त्वम् रावणः स्वयम्। उत्पादयसि मे भूयः सन्तापम् तन्न शोभनम्। स्वम् परित्यज्य रूपम् यः परिव्राजकरूपवान्। जनस्थाने मया दृष्टस्त्वम् स एव हि रावणः। उपवासकृशाम् दीनाम् कामरूपनिशाचरा। सन्तापयसि माम् भूयः सन्तापम् तन्न शोभनम्। अथवा नैतदेवम् हि यन्मया परिशङ्कितम्। मनसो हि मम प्रीतिरुत्पन्ना तव दर्शनात्। यदि रामस्य दूतस्त्वमागतो भद्रमस्तु ते। पृच्छामि त्वाम् हरिश्रेष्ठ प्रिया रामकथा हि मे। गुणान् रामस्य कथय प्रियस्य मम वानरा। चित्तम् हरसि मे सौम्य नदीकूलम् यथारयः। अहो स्वप्नस्य सुखतायाहमेव चिराहृता। प्रेषितम् नाम पश्यामि राघवेण वनौकसम्। स्वप्नेऽपि यद्यहम् वीरम् राघवम् सह लक्ष्मणम्। पश्येयम् नावसीदेयम् स्वप्नोऽपि मम मत्सरी। नाहम् स्वप्नमिमम् मन्ये स्वप्ने दृष्ट्वा हि वानरम्। न शक्योऽभ्युदयः प्राप्तुम् प्राप्तश्चाभ्युदयो मम। किम् नु स्याच्चित्तमोहोऽयम् भवेद्वातगतिस्त्रियम्। उन्मादजो विकारो वा स्यादयम् मृगतृष्णिका। अथवा नायमुन्मादो मोहोऽप्युन्मादलक्षणः। सम्बुध्ये चाहमात्मानमिमम् चापि वनौकसम्। इत्येवम् बहुधा सीता सम्प्रधार्य बलाबलम्। रक्षसाम् कामरूपत्वान्मेनेतम् राक्षसाधिपम्। एताम् बुद्धिम् तदा कृत्वा सीता सा तनुमध्यमा। न प्रतिव्याजहाराथ वानरम् जनकात्मजा। सीताया निश्चितम् बुद्ध्वा हनूमान् मारुतात्मजः। श्रोत्रानुकूलैर्वचनैस्तदा ताम् सम्प्रहर्षयन्। आदित्य इव तेजस्वी लोककान्तः शशी यथा। राजा सर्वस्य लोकस्य देवो वैश्रवणो यथा। विक्रमेणोपपन्नश्च यथा विष्णुर्महायशाः। सत्यवादी मधुरवाग्देवो वाचस्पतिर्यथा। रूपवान् सुभगः श्रीमान् कन्दर्प इव मूर्तिमान्।
स्थानक्रोधे प्रहर्ता च श्रेष्ठो लोके महारथः बाहुच्छायामवष्टब्धो यस्य लोको महात्मनः अपक्रम्याश्रमपदान् मृगरूपेण राघवम् शून्ये येनापनीतासि तस्य द्रक्ष्यसि तत्फलम् अचिराद्रावणम् सङ्ख्येयो वधिष्यति वीर्यवान् क्रोधप्रमुक्तैरिषुभिर्ज्वलद्भिरिव पावकैः तेनाहम् प्रेषितो दूतस्त्वत्सकाशमिहागतः त्वद्वियोगेन दुःखार्तः स त्वाम् कौशलमब्रवीत् लक्ष्मणश्च महातेजः सुमित्रानन्दवर्धनः अभिवाद्य महाबाहुः स त्वाम् कौशलमब्रवीत् रामस्य च सखा देवि सुग्रीवो नाम वानरः राजा वानरमुख्यानाम् स त्वाम् कौशलमब्रवीत् नित्यम् स्मरति ते रामः स सुग्रीवः स लक्ष्मणः दिष्ट्या जीवसि वैदेहि राक्षसी वशमागता न चिराद्रक्ष्यसे रामम् लक्ष्मणम् च महारथम् मध्ये वानरकोटीनाम् सुग्रीवम् चामितौजसम् अहम् सुग्रीवसचिवो हनूमान्नाम वानरः प्रविष्टो नगरीम् लङ्काम् लङ्घयित्वा महोदधिम् कृत्वा मूर्ध्निपदन्यासम् रावणस्य दुरात्मनः त्वाम् द्रष्टुमुपयातोऽहम् समाश्रित्य पराक्रमम् नाहमस्मि तथा देवि यथा मामवगच्छसि विशङ्का त्यज्यतामेषा श्रद्धत्स्व वदतो मम इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 34 सर्गः।